श्रीपरमात्मने नमः। विष्णुसहस्रनामस्तोत्रम्। ॐ यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच सर्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरा सान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं। स्तुवन्ताकं कमर्दन्ता प्राप्नुयां मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं। स्तुवन्नाम सहस्रेण पुरुषः सततोऽतिशः। तमेव चार्जयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायस्तुवन्नमस्त्यस्य यजमानस्तमेव च। अनादिनिधनं विष्णुर्सर्वलोकमहेश्वरम्। लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखविदो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्वैरञ्जनस्तदा। परमं यो महत्तेजः परमं यो महत्तपः। परमं यो महद्ब्रह्म परमं यः परायण। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतायं यवपिता। यतः सर्वाणि भूतानि भवन्त्यादिजुगागमे। यस्यश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः। ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वसत्कारो भूतभव्यभवतृः। भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अद्वयः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहः श्रीमान् केशवः पुरुषोत्तमः। सर्वशिवस्थाणुर्भूतादिनिरत्ययः। सम्भवो भावनो भक्ता प्रभुः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनस्पष्टस्तविष्टास्तविरो ध्रुवः। आग्राह्यस्सास्वतः कृष्णो लोहिताक्ष प्रदर्दनः। नमोदस्त्रिकबुद्धाम वर्मं मङ्गलं वरम्। ईशानः प्राणः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी नन्मी मेधावी विक्रमक्रमः। अनुत्तमो दुरादर्शः कृतज्ञः कलिरात्मवान्। सुरेशः शरणं सर्वविस्मरेता प्रजाभवः। अहं संवत्सरो व्यालः प्रलयः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपरिमे आत्मा सर्वयोगविनिश्चितः। वसुर्वसुमना सत्यात्मा संविदा समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुसदा बभ्रुर्विश्वयोनिस्सुचिस्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपः। सर्वगा सर्वविद्वानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदविप्लविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दश चतुर्भुजः। भाजिष्ठिर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनगोपितयो जेता विश्वयोनिर्वनर्वसु। उपेन्द्रो वामनः प्रासो नमोकासु तिरोर्जितः। अतीन्द्रः सङ्ग्रहः सर्वोऽधिरात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधु। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य बहुश्रीमान्
महात्मा महाद्रधिक महेश्वासो महीभर्ता श्रीनिवासस्ताङ्गदे अनिरुद्धसुरानन्दो गोविन्दो गोविदापते मरीचरित्रमनोहंसा सुवर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापते अमृत्यो सर्वदिक्सिंह सन्धाता सन्धिमान् शिरा अजो धर्मर्षणः शास्ता विश्वात्मा सुरारिः गुरुर्गुरुतमो नाम सत्य सत्यपराक्रमः निमिषो निमिषस्त्रग्री वाचस्पतिरुदारधी आग्रणीर्ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवर्तात्मा संवर्ता संप्रवर्तनः अहं संवर्तको वह्निर्हरिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वधिक विश्वविभुः सत्यदा सत्यदा साधुर्धर्मो नारायणो नरः असंख्येयो प्रणयात्मा विशिष्टा सृष्टिलक्ष्मी सिद्धार्था सिद्धसङ्कल्प सिद्धिदा सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषभर्वा वृषोधरः वर्धनो वर्धमानश्च विभक्तः श्रुतिसागरः सुकुजो दुर्धरो वाणी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः स विविष्टः प्रकाशनः ओजस्तेजो द्विगुरा प्रकाशात्मा प्रतापनः वृत्तस्पष्टाक्षरो मन्त्रश्चन्द्रभास्करद्युतिः अमृतां स्वोद्भवो वादो सुरेश्वरः औषधं जगतश्चेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथा पावनः पावनो नरः कामः कामकर्तातः कामः कामप्रदः प्रभुः युगाधिकृत युगावर्तो नैकमायो महासनः अदृष्टो व्यक्तरूपश्च सहस्रविरज्यते इष्टो विशिष्टः शिष्टे सस्यन्तीनोषो प्रसः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्राण प्राणदो भवतानुजः अपामृतदृष्टानपद प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजदेवः पुरन्दरः अशोकस्तारणस्तार सूरसौरिधरेश्वरः अनुकूला सदावर्ता पद्मे पद्मनिभेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भः शरीरभित् महारुद्रो भक्तात्मा मोक्षो गरुडध्वजः अतुलासर्वो भीमा समयज्ञो हविर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदर्शः महीधरो महाभागो वेगवान् विकासनः उद्भवक्षो प्रणो देव श्रीगर्भः परमेश्वरः कर्णङ्कार कर्ता विकर्ता कानो गुहा व्यवसायो व्यवस्थानः संसारस्तान्तो ध्रुवः प्ररदे परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरजो मायो नेयो नियोन्यः वीरः शक्तिपरां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणवः प्रणवः प्रभुः हिरण्यगर्भः शत्रुघ्नो भाद्रो वायुरथोक्षः विदुःसुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्त्राणु प्राणबीजमप्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णाधर्मयुगो महामखः नक्षत्रनेव्य नक्षत्री क्षमक्षामास्मीयः यज्ञो महेन्द्रस्य कृतं सत्रं सुदाङ्गदे सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुप्रदा सुखा सूक्ष्म सुगोसा सुदस्वरी मनोहरो चितक्रोधो वेदवाहो विदारणः स्वापनासवसो व्याधि नैकात्मा नैककर्मिकृत् वत्सरो वत्सरो वत्सी अर्थगर्भोधनेश्वरः धर्मगुद्धर्म कृद्धर्मी सतस्तमक्षरम् अविज्ञाता सहस्रांशु विधाता गणलक्षणान् गवस्त्रेवि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवो सोदेवर्गुरुः उत्तरो दीर्घोक्ता ज्ञानगम्यः पुरातनः शरीरभूत वृद्धोक्ता कवीन्द्रो भूरिदक्षिणः सोमो प्रथमः सोमो प्रजित् सत्तसत्तमः